राजस्थानराज्याय नैर्वाचनिकरणे अद्य भाजपेति दलं स्वीयं संकल्पपत्रं प्रकाशयेत्। जेपी नड्डा, अमित शाह, गडकरी इत्येतान् समेत्य भाजपा नेतारः कुर्युः युद्धस्तरे प्रचारकार्यं। तत्रैव मल्लिकार्जुन खड्गेः अथ राहुल गान्धिः अपि कांग्रेस्दलाय कुरुतः प्रचारम्। मध्यप्रदेश छत्तीसगढ़ राज्ययोः समाप्तं प्रचाराभियानं। मध्यप्रदेशस्य सर्वेषु 30,200 आसनेषु अथ छत्तीसगढ़ राज्यस्य अवशिष्टेषु 70 आसनेषु श्वः भविष्यति मतदानं। मतदानप्रक्रियायाः अन्तिमसज्जतासु संलग्नः निर्वाचनायोगः। रक्षामन्त्री राजनाथ सिंहः अद्य प्रभृति इंडोनेशिया यात्रायाम्। आसियान रक्षामन्त्रिणाम् उपवेशने करिष्यति सहभागम्। क्षेत्रीयेषु अन्ताराष्ट्रीय सुरक्षा प्रकरणेषु करिष्यति चर्चाम्। इस्राएल सेनायाः अस्ति आक्षेपः। गाजा क्षेत्रस्य सर्वतः बृहति चिकित्सालये प्राप्तानि हमास नियन्त्रणकेन्द्राणि, आयुधानि च। तत्रैव संयुक्तराष्ट्रसुरक्षापरिषदा गाजा क्षेत्रे अनुक्षणं मानवीयसहायतायै कृतं संघर्षविरामपरम् आह्वानम्। शामी इत्यनेन अर्जितानि 7 स्तोभानि। न्यूजीलैंड दलं 70 धावनाङ्कैः पराजित्य 12 वर्षाणाम् अनन्तरं क्रिकेट विश्वचषक प्रतियोगितायाः अन्त्यचक्रे प्राप्नोत् भारतीयं दलम्। कोहली इत्यसौ अपि एकदिवसीय क्रीडावर्गे 50तमं शतकं विनिर्माय सचिनस्य कीर्तिमानम् अतिक्रान्तवान्। अद्य द्वितीयायाम् उपान्त्यचक्रीय क्रीडायां दक्षिणाफ्रीका ऑस्ट्रेलिया दलयोः भवेत् क्रीडासाम्मुख्यम्। अभिवादये, अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः। राजस्थाने विधानसभा निर्वाचनमालक्ष्य अद्य भारतीय जनता पार्टी इति दलं स्वीयं संकल्पपत्रं प्रकाशयेत्। दलस्य अध्यक्षः जेपी नड्डा प्रातः 11 वादने जयपुरे संकल्पपत्रं प्रकाशयेत्। अत्रान्तरे दलस्य अनेके वरिष्ठाः नेतारः उपस्थास्यन्ति। अनुमीयते यत् भाजपादलस्य एतस्मिन् संकल्पपत्रे महिला सुरक्षा, शिक्षा, आजीविका, आधारभूत संरचना, महिला शक्तीकरण इत्येतेषु विषयेषु विशेषतया बलं स्यात्। संकल्पपत्र प्रकाशनानन्तरं जेपी नड्डा दौसा स्थलस्य महुआ सेकराय क्षेत्रयोः प्रचारयात्राम् अपि आचरेत्। विधानसभा निर्वाचनानि आलक्ष्य राजस्थान राज्याय अद्य भवेत् विशिष्टं दिनं, यतः कांग्रेस भाजपा दलयोः वरिष्ठाः नेतारः तत्र निर्वाचनसभार्थं गच्छन्ति। वरिष्ठः भाजपा नेता केन्द्रीयमन्त्री च अमित शाहः अद्य देवली उनियारा विधानसभा क्षेत्रे जनसभां करिष्यति। ततः च राजसमन्द इत्यत्र चारभुजानाथ मन्दिरे दर्शनं पूजनं च करिष्यति। अनन्तरम् असौ राजसमन्दे एव भीमकुम्बलगढ़ विधानसभासनयोः विद्यमानयोः भाजपा प्रत्याशिनोः कृते नैर्वाचनिकं प्रचारं करिष्यति। एतदतिरिच्य उत्तरप्रदेशस्य मुख्यमंत्री योगी आदित्यनाथः निर्वाचनदृशा अजमेर जनपदस्य प्रवासं करिष्यति। पीपलदा, केशोरापाटन, केकड़ी, पुष्कर इत्येतेषु स्थलेषु जनसभाः कुर्यात्। जयपुर अलवर जनपदयोः अपि कुर्यात् सः जनसभाम्। तत्रैव कांग्रेस दलपरतया अशोक गहलोतः यत्र राजस्थान राज्ये प्रचारं कुरुते तं पुरस्कर्तुं कांग्रेस दलाध्यक्षः मल्लिकार्जुन खड्गेः, राहुल गान्धिः चापि अद्य राजस्थान राज्ये प्रचाराभियाने सहयोगं करिष्यतः। राजस्थानस्य सर्वेषु 200 आसनेषु नवंबर मासस्य 25 दिनाङ्के मतदानं भविष्यति। मध्यप्रदेशे आयोक्ष्यमाणाय विधानसभा निर्वाचनाय अथ छत्तीसगढ़ विधानसभायाः 70 आसनेभ्यः आयोक्ष्यमाणाय द्वितीय चरणात्मक निर्वाचनाय प्रचारः गतसायं सम्पन्नः। तत्र मतदानयोजनाय निर्वाचनायोगः सज्जतायां संलग्नः। निर्वाचनायोगः अद्य मतदानदलं तत्र राज्ययोः सम्प्रेषयिष्यति, येन तद्दलं मतदानदिने सकल विधानां व्यवस्थानां समुचितं प्रबन्धनं समाचरेत्। अवधेयं यत् मध्यप्रदेशे सर्वेषु 30,200 आसनेषु श्वः प्रातः 7 वादनतः सायं 6 वादनं यावत् मतदानम् अनुष्ठास्यते।
तत्रैव छत्तीसगढ़राज्ये अपि श्वः एव मतदानम् आयोजयिष्यते इति। तेलंगानाराज्ये विधानसभा निर्वाचनमालक्ष्य प्रचाराभियानं चरमं स्पृशति। राज्ये बुधवासरे नाम प्रत्यावर्तनार्थम् अन्तिमं दिनमासीत्। तेलंगानायाः 19,100 विधानसभा निर्वाचनक्षेत्रेभ्यः नवंबर मासस्य 30 दिनाङ्के मतदानम् आयोजयिष्यते। बुधवासरे हैदराबादस्थले तेलंगाना भाजपादलस्य प्रमुखः केन्द्रीयमन्त्री च जी किशन रेड्डी केसीआर दलं विरुध्य कठोरप्रहारं कृतवान्। अत्रान्तरे सः उक्तवान् यत् प्रवर्तमाने वर्षे भवतः प्रशासनं नैव विजयं प्राप्स्यति, अथ आगामि वर्षे कः शासनारूढः भविष्यति इति तु भारतस्य जनता एव सुनिश्चेष्यति। आज केसीआर निजामाबाद में भाषण देते हुए 2024 में मोदी सरकार जाएगा ऐसा कोलिशन गवर्नमेंट आएगा ऐसा बात कर रहे। केसीआर जी 2024 का पहले बाद में 2023 में आपका सरकार जाने वाले हैं। 2024 में कौन आएगा भारत के जनता तय करते हैं। पहला तो आपका बेटे का आप खुद हारने वाले हैं, आपका पार्टी हारने वाला है, बुरा तरह आपका परिवार हारने वाला है, आपका परिवार का पार्टी हारने वाला है, आपका भ्रष्टाचार पार्टी हारने वाला है, आपका निजाम का पार्टी हारने वाला है। पहला आप 2024 का ख्वाब मत देखो। जम्मू काश्मीरस्य डोडा जनपदे ह्यः महती मार्ग दुर्घटना जाता। डोडा जनपदस्य अस्सर स्थाने लोकयानम् एकम् अनियन्त्रितं भूत्वा प्रायः 300 फीट गह्वर्यां खात्याम् अपतत्। सूच्यमानमस्ति यत् दुर्घटनायाम् एतस्याम् उपचत्वारिंशाः जनाः मृताः, उपविंशाः च व्रणिताः जाताः। व्रणिताः किश्तवाड़ इत्यत्र डोडा इत्यत्र च प्रशासनिकचिकित्सालयेषु प्रवेशिताः आसन्। तत्रैव दुर्घटनायां मृतकान् व्रणितान् च प्रति संवेदनां प्रकटयन् केन्द्रीयमन्त्री डॉक्टर जितेन्द्र सिंहः उक्तवान् यत् प्रधानमन्त्री राष्ट्रिय सहायता कोषात् मृतकपरिजनेभ्यः प्रतिपरिवारं 2 लाख रूप्यकाणि, व्रणितेभ्यः च 50,000 रूप्यकाणि सहायता राशिरूपेण प्रदास्यते। Died on the spot. 19 were found injured, out of whom 6 were injured more seriously, and they have been shifted, some of them to the Government Medical College Hospital in Doda, some of them to the Government Medical College in Jammu. The helicopter service is also sought to be pressed into service whenever required. All relief being provided. Honorable Prime Minister Shri Narendra Modi has also tweeted and announced a relief of or ex gratia of 2 lakh from the Prime Minister Relief Fund to the families of the deceased and 50,000 for the injured. All of us are actually in this hour of grief with the families, although there is no compensation for the lost ones. विदेश मंत्री डॉक्टर एस जयशंकरः उक्तवान् यत् भारतं खालिस्तानीय पृथक्तावादिनः कथमपि हत्यान्वीक्षणं नैव निराकरोति, परं भारतेन कनाडादेशः कथितः अस्ति यत् सः एतस्मिन् हत्याप्रकरणे भारतप्रशासनस्य गुप्तचराणां संलिप्तताविषये स्वीयारोपाणां साक्ष्याणि प्रापयेत्। डॉक्टर जयशंकरः गतदिने लण्डन् नगरे वरिष्ठपत्रकारेण लियोनेल बार्बर इत्यनेन समं वार्ताप्रसङ्गे उक्त वक्तव्यं प्रकाशितवान्। रक्षामंत्री राजनाथ सिंहः 2 दिनात्मिकीं यात्रामुद्दिश्य अद्य इंडोनेशिया देशं गच्छेत्। अत्रान्तरे राजनाथ सिंहः इंडोनेशिया देशे आयोक्ष्यमाणे आसियान देशानां रक्षामन्त्रिणां 10मे उपवेशने सहभागितां समाचरिष्यति। 2 दिवसीये स्वीये इंडोनेशिया यात्रावधौ रक्षामंत्री क्षेत्रीयान्ताराष्ट्रिय सुरक्षा प्रकरणानि आलक्ष्य उपवेशनं सम्बोधयिष्यति। आसियान देशानां रक्षामन्त्रिणाम् उपवेशनात् पृथक् राजनाथ सिंहः सम्मेलने उपस्थितानां देशानां रक्षामन्त्रिभिः समं द्विपक्षीयाः वार्ताः अपि आचरिष्यति। सहैव पारस्परिकहितं निध्याय सम्बन्धानाम् इतोपि सुदृढीकरणे रक्षासहयोगप्रकरणेषु च चर्चां समाचरिष्यति इति।
इस्राएल् सेनायाः आक्षेपः अस्ति यत् गाज़ा क्षेत्रस्य सर्वतः बृहति चिकित्सालये हमास नियन्त्रणकेन्द्राणि अथ आयुधानि प्राप्तानि सन्ति। तत्रैव संयुक्तराष्ट्रसुरक्षापरिषदा गाज़ाक्षेत्रे अनुक्षणं मानवीयसहायताप्रेषणाय सङ्घर्षविरामपरम् आह्वानं कृतम् अस्ति। मोहम्मद शामी इत्येतस्य 7 क्रीडकानां पराजयपुरस्सरं विश्वचषकप्रतियोगितायाः उपान्त्यचक्रे भारतेन न्यूजीलैण्ड् दलं 70 धावनाङ्कैः पराभूतम्। अथ 12 वर्षानन्तरं भारतं विश्वक्रिकेट्-चषकप्रतियोगितायाः निर्णायकचक्रे प्रविष्टवत्। प्रथमं क्रीडता भारतीयदलेन 97,300 धावनाङ्काः अर्जिताः। अत्रान्तरे विराटकोहली एकदिवसीयस्पर्धावर्गे स्वीयं 50तमं शतकम् अर्जितवान्। विराटकोहली 49 धावनाङ्केषु स्वीयम् अर्धशतकम् अर्जित्वा सचिन तेण्डुल्करस्य इतिहासम् अपि स्वीयनाम्नि कृतवान्। अत्रान्तरे तेन 100 धावनाङ्केषु स्वीयं शतकं प्रपूरितं। प्रत्युत्तरे न्यूजीलैण्ड् दलेन 27,200 धावनाङ्काः एव अर्जिताः। सर्वे क्रीडकाः च क्रीडातः बहिर्भूताः। इत्थम् एतस्मिन् क्रिकेट् विश्वचषके भारतेन अनुक्रमम् एषः 10मः जयः प्राप्तः अस्ति। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन् मङ्गलं भूयात्।